पवमानस्वर्जनः पवित्रेण विचर्षणिः गोदास पुनातु मां पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदपवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने कृत्वा क्रतोकं रणो यत्ते पवित्रमर्तिषि अग्ने विदधमन्तरा ब्रह्मदेन पुनीमहे भाभ्यां देव सविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वे स्तनुवो वेदपृष्ठाः तया मदन्तस्सधमाद्येषु वयज्ञस्य मपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातो पादप्राणेन शिरोमयो भोः त्या वा पृथिवी वयसापयोभिः तदावरी यज्ञे मा पुनीताम् अषद्भिः सविदस्त्रिभिः परिशिष्टैर्देवमन्वभिः अग्ने दक्षये पुनाहि मा येन देवा अपुनताम् येनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणाम् इदं ब्रह्म पुनीमहे यप्पावमानीरध्येति ऋषिभिः सम्भतगं रसं सर्वगं सपोदमस्नाति सुदितं मातरिश्वना पावमानेर्य अध्येते ऋषिभिः सम्भतगं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमाने स्वस्ययनेः सुदुघाहि वयस्वतीः ऋषिभिः सम्भतोरसः ब्राह्मणे समृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथ अमं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्ययनेः सुदुघाहि घटश्रुतः ऋषिभिः सम्भृतोरसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा येन सहस्रधारेण पावमान्यः पुनन्तु प्राजापत्यं पवित्रं सदाद्यामगं हिरण्मयं येन ब्रह्मविदो वयं बोधं ब्रह्म पुनीमहे इंद्रस्वनेते सहमा पुनातो सोमस्वस्त्या वरुणः समीच्या इमो राजा प्रमृणाभिः पुनातु मा कातवेदामोर्जयन्त्या पुनातो भोद्भुवस्वः तच्छंयोरावृणीमहे कातुं यज्ञाय कातुं यज्ञपतये दैवे स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नास्तद्विपदे सञ्चदस्पदे ॐ शान्तिः शान्तिः शान्तिः।
నాంచారమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు నీరిలోన తల్లడించి నీకే తల వంచి నీరి కింద పులకించి నీరమణుండు గోరికొన చెమరించి కోపమే పచరించి గోరికొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మ గోరికొన చెమరించి కోపమే పచరించి సారెకు నీ అలుకయిటే సాలించవమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ పోయమ్మ అమ్మమ్మ ఏమమ్మ అలమేల్ మంగ నాంచారమ్మ తమ్మి ఇంట నలరు కొమ్మ తమ్మి ఇంట నలరు కొమ్మ ఇంద్రశ్చవాత్రక్రమజత్వయాయం వృత్రం వధ్యాన్ మిత్రస్యాజవరో నద్యాసి రుజాశుధ్రువాచక్షుపాసి పాతైనం ప్రాంజం పాతైనం ప్రత్యంజం పాతైనం దర్యంజం జగ్మపాత ఆవిర్మర్యావిత్తో అగ్నగః పాతిరావిత్త ఇంద్రో వృద్ధస్రావ ఆవిత్త పూజా విత్తవేద भोजाद मृत्योपाक्योजोतकोश्च प्रदामते हिरण्यरूपावटतो विलोकवुभायन्द्रावदेतः आरोहतं वरुणमित्रगत्तं ततज्जक्षातामदेतं ततञ्च मित्रोऽधिवरो नोति सोमज्जद्वाद्युम्नेनाभिषञ्जाम्यज्ञाप्राजातदोर्यज्जवज्जात इन्द्रज्जेन्द्रियेण मरुतमोजातक्षत्राणाञ्चत्रपादरेऽद्यदेदित्योन्वाहे मुन्दे वादवत्तन्दरोवत्तं महते क्षत्राय महते ज्येष्ठाय महते यानाराज्याय हेमाममज्ज पुत्रमज्ज विदे वेदवत्करवराजेदवपञ्चालराजा सोमोऽस्माकं ब्राह्मणानां राजा
अपरवादस्वरदपत्याविष्टान्नावज्जलन्ति सतिजा इयानाः तावत्रन्नधरागदत्ताहिं वच्चमनुरेयमानाः विट्टोरविक्रमाणमदविट्टोरविक्रान्तपदविट्टोक्रान्तपाधि प्रजापतयत्वदयदान्यो विश्वारूपान् वृता बभूव गामास्तकमन्तन्नास्त्वयज्ञस्यामदयोरयिना रुद्रयत्ते कविपरन्नाम तत्त्वेव तवन्दमे तवादिस्वाहा अन्याधायेत्वादुदायेत्वारिष्टपर्वोणः मरुदां पृथवेन दयामुनादासमिन्द्रियेण आदायन्द्रदेवजन्तोराडालयुक्तादो ब्रह्मदाविदादाम ज्येष्ठारथमदयन्तग्रहत्तारत्वेऽन्ते वयवदे स्वस्वान् अन्नये गृहपतये स्वाहा सोमाय वनस्पतये स्वाहा इन्द्रस्येन्द्रियाय स्वाहा मरुदामोजादे स्वाहा देवी मातर्मामाहिर्मो अहं त्वाम् ब्रह्मकल्पं ब्रह्मादि वेदायस्तप्तवरोणोदितत्यौजाः इन्द्रो ओधिषो ओजा रुद्रो ओदिदेवाः प्रियङ्करत्रयत्करभोजकर इन्द्रजवज्रो ओजिते रामेरुध्य अग्निप्रदधर्माणस्वदित्यशानाग्निप्रदधर्माणस्वदेः आञ्च विषो वेदस्वाहा सूर्यस्तरस्विभिर्यतत्त्वगाधजातानां मध्यमेत्याय सवित्रा प्रसवित्रा सरस्वत्या वाचा अष्टारोपे पोटामधिपरिन्द्रेणास्मै वितर्वप्रसौतो सवित्रा प्रासवित्रा सरस्वत्या वाचा अष्टारोपे पोट्टापथभिरिन्द्रेणास्मै बृहस्पतेना ब्रह्माणावरोणेनोजादाग्निना तेजसा सोमेन राज्ञा विष्णोना देवता जातसंयमं यज्ञं विष्णोमाप्तमानि अश्वभ्यां पच्चसरस्वत्ते पच्चस्वेन्द्राय सुत्राम्ने पच्चस्व आयो पूत पवित्रेण पत्यं गोमोहतिश्रुतः इन्द्रध्वजज्जतकः सुविदङ्गयवामन्दोयवं यज्जदादाञ्जनपूर्वं वियोज इह हे एषाङ्गणयवोजानाने वर्गितो नमा उच्चन्न जग्मः पयामरेहेतो दुष्टभ्यां द्वादरस्वत्तेन्द्राय रुद्राम्ने युवग्धुरामत्यना नमोजा दुरहदता विभानादो वत्पते इन्द्रं कर्मस्वावतम् पुत्रमेव पितराश्चराभयन्तावदन्तार्वैर्दग्धधनाभिः यत्सुरापं व्यपे वत्तदेभिः सरस्वतेत्तामकवन्नविष्णते ज्ञानप्रथमं मनस्तत्त्वाय सविता धियाः अग्न्यञ्ज्योतिर्निजान्याद्या भारते नमनाथ वयं देवस्य सवितुस्तवे स्वर्गेयाय सत्याः युक्ताय सविता देवान् स्वर्गो यतो धियादिवम् जगज्योतिकरिष्टतस्य पिता प्रथोपादितान् जदेवनावुदयन्ते धियो विप्राविप्तस्य प्रगतो वेपच्युताः यहोत्रादुदेवजनाविदेकजन्मये देवस्य सवितुः परिष्टुतिः देवां ब्रह्मा पूर्वन्नमो भर्विश्लोकाय तपत्ते एव धूरेः हिमन्तविश्वे अमृतस्य पुत्रा आये धामा दिव्याय दत्तः यस्य प्रयाणमन्वर्णयत्ययस्येवस्य महिमा नमोजत यः पार्थिवाय ममेतयेतदोरजाग्रहदेवस्य पितामाहित्वना देवादविदप्रथोपयज्ञं प्रथो वा
प्रसोव यज्ञपादम्भगाय दिव्योगन्धर्वकेतपोकेतन्न पुनादवाचस्पतर्वाचन्न स्वदतो मन्नो देवतवितर्यज्ञं प्रणाय देवाव्यग्धकविदग्धसत्राजितं धनजिदग्धर्जितं विचास्तो मङ्गलसमन्त्रयगायत्रेणारतं धरं मृगद्गायत्रवत्तनि स्वाहा देवचद्वादवितप्रादवेद्यार्बाहुभ्यां पोष्टास्ताभ्याम् आदादेगाय चन्ददाङ्गरत्वप्रदव्या तदत्तादज्ञम्बोरेक्षामङ्गरत्वदाभरा श्रेष्ठोभेनच्छन्दासाङ्गरत्वद अभ्रेरधिनार्यासत्वया वयमग्निङ्गदाके मकनेतं तदस्ताजागतेरच्छन्दासाङ्गरस्वते प्रदोर्तं वाजन्नाद्रावरेक्षामनोसंवदम् दिविते जन्मा परममन्तरिक्षेतवनाभिपृथिव्यामुदयो निरुते जाथा राधाभं जपमत्मन्यामे वृषन्वतो अग्निं वरन्दमत्मजं योगे योगे तवत्तारं वाजे वाजे हवामहे तका इन्द्रामोदये ततोर्वन्नेक्यावक्यामनसत्ते रुद्रस्वगानाबद्धं मयो भूरेः पूर्वान्तरिक्षं वेः स्वस्तिगो योजरभाजान कण्मन्वोट्टादयुजातक दिव्या तदत्तादग्निम्बोरेष्टामङ्गलस्वदाभार अग्निम्बोरेष्टामङ्गलस्वदज्जमो अग्निम्बोरेष्टामङ्गलस्वद्भारिष्यामः आन्वाक्यरुणधामङ्गमङ्गदन्वानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्राचारत्वेर्नद्या वा पृथिवी आदादन्ता आगत्य वाज्यद्वानग्धर्वामुधोपितो नुते अग्निग्धदत्ते महदचक्षुरानुते कटते आक्रम्य वाजन् पृथिवे मग्नमित्यरुचात्वं भूमेवत्यायानोक्तोहयदक्कने मतं वयं योस्ते पृष्ठं पृथिवे ददत्तमात्मान्तरिक्षग्धतमुद्रो योनेः विद्याय चक्षुरात्वमदक्षपदं नतः उग्रां महते सौभागायात्मादात्तानाद्रविणोदावाजन्न वयं गव्यामतपतो पृथिव्याय यङ्कन् योस्ते पृष्ठं पृथिवे सदत्तमात्मान्तरिक्षग्धसमुद्रो योनिः विद्याय चक्षुरात्वमदक्षपदन्नतः उत्क्राममहते सौभागायात्मादात्तानाद्रविणोदावाजन् अयग्गव्यामसमतो पृथिव्या अग्निं खनन्त उपस्थे अस्याः उदक्रमेन्द्रविणोदावाञ्जर्वाकस्तलोकगतकृतं पृथिव्याम् अदक्कनेमदुपदेकमग्निङ्गसौरुहानाधिनाकामुत्तमाम् आत्माजघर्मणदागतेन प्रतिष्ठयन्तं वानानि विश्वा कृतन्ते मृगन्धं वजट्टमन्नैरपथं दृशानम् आविश्वद प्रत्यञ्जं विकर्मरक्तदावनादादज्योषेत मर्यश्रेष्मगजद्धरेण अग्निर्नाभिमुखेदन्वाजत्पुराणः परिवाजापतिकविरग्निर्हव्यान्यक्रमेत तथात्रात्राणि दाशुषे हरित्वाग्ने पुरं वयं विप्रग्धीमहे ऋषध्वरेणं दिवे दिवे भेत्तारं बङ्गुरावताम् तमग्नेत्यवित्तमाचक्ररत्तमत्वत्तमत्वानत्वरि तं वनेभ्यत्तमोषधेभ्यत्तं टडाण्डपतेजायजयतिः देवस्यत्वादवितप्रादवेश्वरान्ताहुभ्यां गोष्ठास्ताभ्यां पृथिव्या तदत्तादग्निम्बोरेष्यामङ्गलस्त्वत्कानामि योदिष्पन्तं त्वाज्ञातप्रदेकमजद्रेण भानुनादेज्जातं इवं प्रजाभ्यो हिग्गसन्तं पृथिव्या तदत्तादग्निम्बोरेष्यामङ्गलस्त्वत्कानामः अपां पृष्ठमादयोनेरग्नेस्तामुद्रमपि तप्पिण्वामानं वर्धमानो महावाचपुष्कारे दिवो मात्रायावरिम्ना प्रादद्वा धर्मादस्तो वर्मादस्तोच्छिद्रे बगुले बुभे यजस्वते संवादातां पृतमग्निम्बोरेष्यं संवादाताग्दस्वर्विदा समेते उराधात्मना अग्निमन्तर्भारिष्यन्ते ज्योतिष्पन्तमजस्रमिते पुरीष्योदविश्वभार अथर्वात्वा प्रथमो निरामन्तदग्ने त्वामग्ने पुष्कार
निरामन्तत मूर्ध्राविद्वज्जवागताः समुत्वादध्यङ्गिषपुत्र एते अथर्वणः ग्रहणं पुरन्दरं समुत्वापात्यवृषासमेते दत्स्युहन्तामं धनञ्जयज्ञरणे रणे ईदाहो दत्सो लोकेति कृत्वान्तदया यज्ञज्ञो कृतत्रयोनो देवावीर्देवानविदायजास्यज्ञे प्रदत्तजामाने वयोदाः गोदाहो विदाने विदानस्येदोदिवादश्चक्राः अब्धवरदं भरतुजे यज्ञो अग्निः अग्नेदत्तमहाउराधिरोजस्वदेववीदामः देवमग्ने अरुढं यद् प्रादत्तदर्शतम् आयुः दधाति पुरस्तात् वृक्षस्य अवनीयैर्जवनीयः इति आहुः पुरस्तात् हि आयुषः भुङ्क्ते मध्यतः अवनीयैर्जवनीयः इति आहुः मध्येन हि आयुषः भुङ्क्ते उत्तरार्ध इत्युत्तरार्धे अवनीयैर्जवनीयः इति आहुः उत्तमेनेत्युतमेन हि आयुषः भुङ्क्ते वैश्वदेव्यामिति वैश्वदेव्यां ऋचिसस्यमानायाम् अवेति नयति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्राजाः प्रजास्विति प्राजासु एव आयुः दधाति यज्ञेन वै देवाः सुवर्गमिति सुवहागं लोकम् आयन्ते अमन्यन्त मनुष्याः नः अन्वा भविष्यन्तीत्यनु आभविष्यन्ति इति ते संवत्सरेणेति संवत्सरेण योपयित्वा सुवर्गमिति सुवहागं लोकम् आयन्नेतं ऋषयः ऋतुग्रहैरित्यऋतुग्रहैः एव अनुप्रेति अजानन्ने यद् ऋतुग्रहा इत्यऋतुग्रहाः गृह्यन्ते सुवर्गस्येति सुवहागस्य लोकस्य ज्ञात्या इति प्राज्ञाति द्वादश गृह्यन्ते द्वादश मासाः संवत्सर इति संवत्सरः संवत्सरस्येति संवत्सरस्य प्रज्ञात्या इति प्राज्ञाति सः प्रथमौ गृह्येते इति सः उत्तमावित्युतमौ द्वौ द्वाविधि द्वौ द्वौ ऋतु इति उभयतो मुखमित्युभयतः मुखं ऋतुपात्रमित्युऋतुपात्रं भवति कः हि तद् वेद यतः ऋतूनां मुखं ऋतुना प्रेति इष्या इति षड् कृत्वा आह षड् वै ऋतवः ऋतून् एव प्रीणाति ऋतुभिरित्यऋतुभिः इति चतुष्पद इति चतुः पदः एव पशून् प्रीणाति द्विः पुनः ऋतुना आह द्विपद इति द्विपदः एव प्रीणाति ऋतुना प्रेति इष्या इति षट् कृत्वा आह ऋतुभिः इति चतुः तस्मात् चतुष्पाद इति चतुः पादः पशवः ऋतून् उपेति जीवन्ति द्विः पुनः ऋतुना आह तस्मात् द्विपाद इति द्विपादः चतुष्पद इति चतुः पदः पशून् उपेति जीवन्ति ऋतुना प्रेति इष्या इति षट् कृत्वा आह ऋतुभिरित्यऋतुभिः इति चतुः द्विः पुनः ऋतुना आह आक्रमणमित्याक्रमणम् एव तत् सेतुं यजमानः कुरुते सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्या इति प्राज्ञात्यै न अन्यः अन्यम् अनुप्रेति पद्येत यत् अन्यः अन्यम् अनुप्रपद्येतेत्यनुप्रपद्येत ऋतुः ऋतुम् अन्विति पद्येत ऋतवः मोहुकाः स्युः प्रसिद्धमिति प्रसिद्धम् एव अध्वर्युः दक्षिणेन प्रेति पद्यते प्रसिद्धमिति प्रसिद्धं प्रतिप्रस्थातेति प्रतिप्रस्थाता उत्तरेणेत्युत्तरेण तस्मात् आदित्यः षड् मासः दक्षिणेन येति षड् उत्तरेणेत्युत्तरेण उपयाम गृहीत इत्युपयाम गृहीतः असि सकुं सर्प इति सर्पः असि अगुंहस्पत्यायेत्यगुंहः पत्याय त्वा इति आह
अस्ति त्रयोदश इति त्रयः दशः मासः इति आहूतम् एव तत् प्रीणाति सुवर्गायेति सुमहागाय वै एते लोकाय गृह्यन्ते यत् ऋतुग्रह इत्यतो ग्रहाः ज्योतिः इन्द्राग्नि इति इन्द्र अग्नि यद् ऐन्द्राग्नमित्यै इन्द्र अग्नं ऋतुपात्रेणेत्युर्दुपात्रेण गृह्णाति ज्योतिः एव अस्मै उपरिष्टात् दधाति सुवर्गस्येति सुवहागस्य लोकस्य प्रज्ञात्या इति प्रज्ञाति ओजो भृतावित्योजः भृतौ वै एतौ देवानाम् यद् इन्द्राग्नि इति इन्द्र अग्नि यद् ऐन्द्राग्न इत्यै इन्द्र अग्नः गृह्यते ओजः एव अवेति रुन्धे वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्रजाः असौ आदित्यः शुक्रः यद् वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति तस्मात् असौ आदित्यः सर्वाः प्रजा इति प्रजाः प्रत्यङ् उदिति एति तस्मात् सर्वः एव मन्यते मां प्रति उदिति अगात् इति वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेण गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्रजाः तेजः शुक्रः यद् वैश्वदेवमिति वैश्वदेवं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति प्रजास्विति प्रजासु एव तेजः दधाति इन्द्रः मरुद्भिरिति मरुद्भिः सांविद्येनेति सांविद्येनामाध्यन्दिने सवने वृत्रम् अहन् यद् माध्यन्दिने सवने मरुत्वतीयाः गृह्यन्ते वार्त्रघ्ना इति वार्त्रघ्नाः एव ते यजमानस्य गृह्यन्ते एतस्य वृत्रं जघ्नुषः ऋतवः अमुष्यन् सः ऋतुपात्रेणेत्युर्दुपात्रेण मरुत्वतीयान् अगृह्णात् ततः वै सः ऋतून् प्रेति अजानात् यद् ऋतुपात्रेणेत्युर्दुपात्रेण मरुत्वतीयाः गृह्यन्ते ऋतूनां प्रज्ञात्या इति प्राज्ञाति वज्रं वै एतं यजमानः भ्रातृव्याय प्रेति हरति यद् मरुत्वतीयाः उदिति एव प्रथमेन गच्छति प्रेति हरति द्वितीयेन शृणुते तृतीयेन आयुधं वै एतद् यजमानः समिति कुरुते यद् मरुत्वतीयाः धनुः एव प्रथमः ज्या द्वितीयः इषुः तृतीयः प्रतीति एव प्रथमेन धत्ते एवीति सृजति द्वितीयेन विद्यति तृतीयेन इन्द्रः वृत्रं हत्वा परां परावतमिति परावतम् अगच्छत् अपेति अराधम् इति मन्यमानः सः हरितः अभवत् सः एतान् मरुत्वतीयान् आत्मस्मरणानित्या आत्मस्मरणान् अवश्यत् तान् प्राणमिति आत्मानं तृतीयेन आत्मस्मरणा इत्यात्मस्मरणाः वै एते यजमानस्य गृह्यन्ते यत् मरुत्वतीयाः प्राणमिति प्राणम् एव प्रथमेन शृणुते अपानमित्यपानं द्वितीयेन आत्मानं तृतीयेन इन्द्रः वृत्रम् अहन् तं देवाः अब्रुवन् महान् वै अयम् अभूत् यः वृत्रम् अवधीत् इति तद् महेन्द्रस्येति महा इन्द्रस्य महेन्द्रत्वमिति महेन्द्र त्वं सः एतं माहेन्द्रमिति महा इन्द्रम् उद्धारमित्युद्धारम् उदिति अहरत वृत्रं हत्वा अन्यासु देवतासु अधीति यद् माहेन्द्र इति महा इन्द्रः
गृह्यते उद्धारमिच्युतो हारं एव तं यजमानः उदिति हरते अन्यासु प्रजास्विति प्राजासु अधीति शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति यजमानदेवत्य इति यजमानदेवत्यः वै माहेन्द्र इति माहा इन्द्रः तेजः शुक्रः यत् माहेन्द्रमिति माहा इन्द्रं शुक्रपात्रेणेति शुक्रपात्रेण गृह्णाति यजमाने एव तेजः दधाति अदितिः पुत्रकामेति पुत्रकामा आसाध्येभ्यः देवेभ्यः ब्रह्मोदनमिति ब्रह्मोदनम् अपचत् तस्यै उच्छेषणमिच्युतो शेषणम् अदधुः तत् प्रेति आश्नात् सारेतः अधत्ता तस्यै चत्वारः आदित्याः अजायन्त सा द्वितीयम् अपचत् सा अमन्यत उच्छेषणादिच्युतो शेषणात् मे इमे अज्ञता यद् अग्रे प्रादिश्यामीति प्राशिष्यामि इतः मे वसीयागुंसः जनिष्यन्ते इति सा अग्रे प्रेति आश्नात् सारेतः अधत्ता तस्यै व्यर्थमिति विरुद्धम् आण्डम् अजायत सा आदित्येभ्यः एव तृतीयम् अपचत् भोगाय मे इदं श्रान्तम् अस्तु इति ते अब्रुवन् परं वृणामहे यः अतः जायाते अस्माकं सहायकः असत् यः अस्य प्रजायामिति प्रजाया अमृध्याते अस्माकं भोगाय भवात् इति ततः विवस्वान् आदित्यः अजायत तस्य वै इयं प्रजेति प्राजा यत् मनुष्याः तासु एकः एव वृद्धः यः यजते सः देवानां भोगाय भवति देवाः वै यज्ञात् रुद्रम् अन्तः आयन् सः आदित्यान् अन्वाक्रमतेत्यनु आक्रमताते द्विदेवत्यानिति द्विदेवत्यान् प्रेति अवद्यन्त तान् न प्रतिप्रेति अयच्छन् तस्मात् अपीति वध्यं प्रपन्नमिति प्रापन्नं न प्रतिप्रेति यच्छन्ति तस्मात् द्विदेवत्येभ्य इति द्विदेवत्येभ्यः आदित्यः निरति गृह्यते यत् उच्छेषणादिच्युतो शेषणात् अजायन्त तस्मात् उच्छेषणादिच्युतो शेषणात् गृह्यते तिसृभिरिति तिसृभिः ऋग्भिरित्रिभिः गृह्णाति माता पिता पुत्रः तत् एव तत् मिथुनम् उल्बं गर्भः जरायु तत् एव तत् मिथुनं पशवः वै एते यत् आदित्यः ऊर्गदधि दध्ना मध्यतः श्रीणाति ऊर्जं एव पशूनां मध्यतः दधाति श्रुतातङ्केनेति श्रुता आतङ्केन मेध्यत्वायेति मेध्यत्वाय तस्मात् आमापक्वं दुहे पशवः वै एते यत् आदित्यः परिसृत्येति परिसृत्य गृह्णाति प्रतिरुध्येति प्रतिरुध्य एव अस्मै पशून् गृह्णाति पशवः वै एते यत् आदित्यः एषः रुद्रः यत् अग्निः परिसृत्येति परिसृत्य गृह्णाति रुद्रात् एव पशून् अन्तः दधाति एषः वै विवस्वान् आदित्यः यद् उपागुंसु सवन इत्युपागुंसु सवनः सः एव सापीठमिति सोमापीठं परिदिशये येति तृतीयसवनादिति तृतीयसवनात् विवस्वान् आदित्य एषः ते सोमपीठ इति सोमापीठः इति आह विवस्वन्तम् एव आदित्यं सोमपीठेनेति सोमपीठेन समिति अर्थयति या दिव्या वृष्टिः दया त्वा श्रीणामि इति वृष्टिकामस्येति वृष्टिकामस्य श्रीणीयात् वृष्टिम् एव वेति रुन्धे
यदि ताजक प्रस्कंदे दिदि प्रास्कंदे एत वर्षुकः वर्जन्यः स्यात् यदि चिरम् अवर्षुकः न साधयति असन्नात् हि प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते न अन्विति वषट् करोति यत् अनुवषट् कुर्यादित्यनो वषट् कुर्यात् रुद्रं प्रजा इति प्राजाः अन्वसृजेदित्यनो अवसृजेत् न हुत्वा अन्विति ईक्षेत यत् अन्वीक्षेतेत्यनो ईक्षेत चक्षुः अस्य प्रमायुगमिति प्रामायुगं स्यात् तस्मात् न अन्वीक्षयित्यनो ईक्ष्यः अन्तर्यामपात्रेणेत्यन्तर्यामपात्रेण सावित्रम् आग्रयणात् गृह्णाति प्रजापतिरिति प्रजापतिः मयि एषः यद् आग्रयणः प्रजानामिति प्राजानां प्रजननायेति प्राजननाय न साधयति असन्नातिः प्रजा इति प्राजाः प्रजायन्त इति प्राजायन्ते नान्विति वषट् करोति यद् अनुवषट् कुर्यादित्यनो वषट् कुर्यात् रुद्र प्रजा इति प्राजाः अन्ववसृजेदित्यनो अवसृजेत् एषः वै गायत्रः देवानां यत् सविता एषा गायत्री लोके गृह्यते यद् आग्रयणः यद् अन्तर्यामपात्रेणेत्यन्तर्यामपात्रेण सावित्रम् आग्रयणात् गृह्णाति स्वात् एव येनं योनेः निरुति गृह्णाति विश्वे रोचनो रोचमान शोभनः शोभमानः कल्याणः చెరు
వరుడు అతడు నీలకుందలికి చాలుకొని ఇద్దరికి జంట తగును. నీలవరుడు అతడు నీలకుందలికి చాలుకొని ఇద్దరికి జంట తగును. तृतीयं सवनं न उदिति अयच्छन्नेते सवितारं प्रातःसवनभागमिति प्रातःसवनभागं सन्तं तृतीयसवनमिति तृतीयसवनम् अभिपरीति अनयन् ततः वै ते तृतीयं सवनम् उदिति अयच्छन् यत् तृतीयसवन इति तृतीयसवने सवित्रः गृह्यते तृतीयस्य सवनस्य उद्यत्या इत्युतो यत्यै सवितृपात्रेणेति सवितृपात्रेण वैश्वदेवमिति वैश्वदेवं कलशात् गृह्णाति वैश्वदेव्य इति वैश्वदेव्यः वै प्रजा इति प्राजाः वैश्वदेव इति वैश्वदेवः कलशः सविता प्रसवानामिति सवानाम् ईशे यत् सवितृपात्रेणेति सवितृपात्रेण वैश्वदेवमिति वैश्वदेवं कलशात् गृह्णाति सवितृप्रसूत इति सवितृप्रसूतः एव अस्मै प्रजा इति प्रजाः प्रेति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वैशैर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నె నీ రాశి కూటమి గలిగిన రాశి
కుంభముల కొమ్మకును కుంభరాశి చెలగోరి మధ్యకును సింహరాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి చిన్ని మకరాంతపు పయ్యద చేడకు మకర రాశి కన్నెపాయపు సతికి కన్నె రాశి చిన్ని మకరాంతపు పయ్యద చేడకు మకర రాశి కన్నెపాయపు సతికి కన్నె రాశి వన్నెమై పైడి తుల దూగు వనితకు తులారాశి తిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి వృషభరాశి గామిడి గుట్టు మాటల సతి కర్కాటక రాశి
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ